स्तुमन्यः ओ विश्वानिदेव सवितर्तुरितानि परासु वा यद्भद्रं तन्न आसु वा वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवम् तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः नमः पाणिनिपात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः नमः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे 70तमः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे वयं तावत् आदौ इच एकाचों प्रत्ययवच्चेति सूत्रे उदाहरणं यत् प्रदत्तं यत् श्रियमात्मानं मन्यते श्रीमन्यं कुलम् इति विगतपाठे आरब्धस्य विचारस्य विशिष्टं कञ्चन सिद्धान्तं पठितवन्तः। तत्र उक्तं भाष्यकारवचनात् श्रीशब्दस्य ह्रस्वः मुम् अमोहो मुममोह च अभावः भवति। अतः तत्र शिमन्यम् इति उदाहरणम् अस्माभिः साधितम्। ततः परं भूते इति कश्चन विशिष्टः अधिकारः अत्र आरब्धः वर्तमाने लट् इति सूत्रं यावत् एषः अधिकारः भवति इत्युक्तम्। ततः करणे यजः इति सूत्रम् अस्माभिः पठितं। करणे उपपदे भूतार्थयजेर् भूतार्थात् यजेः णिनिः स्यात् कर्तृर्थे इति तस्य अर्थः दृष्टः। सोमेन इष्टवान् सोमयाजी इति उदाहरणं साधितम्। अग्निष्टोमेन इष्टवान् इति अग्निष्टोमयाजी इति रूपं च णिनि प्रत्ययान्तम् अस्माभिः साधितम्। ततः परं सूत्रं पठितं कर्मणि हनः। तत्र करणे उपपदे भू यः धातुः तस्मात् भूतार्थात् भूतकालार्थे यः धातुः भूतकालक्रियावृत्तिः यः यज धातुः तस्मात् णिनिः इति प्रत्ययः भवति इति तस्य अर्थः दृष्टः। अपि च पितृव्यघाति इति उदाहरणं तत्र साधितम्। कर्मणि इत्येतत् सहे च इति यावदधिक्रियते नाम एतत् सूत्रं यावत् तत्र कर्मणि इत्यस्य कर्मणि हनः इत्यतः कर्मणि इत्यस्य अनुवर्तनं भवति इत्युक्तम्। तदनन्तरम् अन्यः सूत्रम् अस्माभिः पठितं पठ्यमानं च अस्ति ब्रह्म भ्रूणवृत्रेषु क्विप् इति। तत्र एते एतानि कानिचन अत्र उपपदानि परिगणितानि वर्तन्ते ब्रह्मन् भ्रूण वृत्र एतानि यदा कर्मभूतानि भवन्ति तदा कर्म रूपेषु उपपदेषु एतेषु भ्रूणादिषु ब्रह्मादिषु अ, तत्र हन् यः धातुः भवति ततः भूते क्विप् प्रत्ययः भवति इति तत्र अस्माभिः पठितम्। भूतार्थे क्विप् अत्र पठ्यमानः वर्तते सामान्यतया कर्तृर्थे क्विप् क्विप् च इत्यनेन पूर्वं पठितः यस्य कालेन तथा विशेषेण सम्बन्धः न उच्यते अत्र तु क्विप् प्रत्ययस्य कालेन सह सम्बन्धः अस्ति इत्यपि तत्र स्मर्तव्यम्। अत एव उक्तम् एषु कर्मसु उपपदेषु हन्तेर्भूते क्विप् स्यात् कर्तृर्थस्तु भवत्येव। ततः मन्यः अत्र ब्रह्मः भ्रूणः इति उदाहरणद्वयं वृत्रः इत्यपि उदाहरणं तत्र साधितम्। इमानि उदाहरणानि तत्र गते पाठे अस्माभिः साधितानि आसन्। एतावान् विषयः
तत्र गते पाठे पठितः अभूत्। सप्ततितमः पाठः एषः आसीत्। अधुना तावत् अस्माकं क्रमे पूर्वकृदन्तप्रकरणस्य अस्य एकसप्ततितमः पाठः आरब्धः भवति। प्रवृत्तं पाठं पुरस्कृत्य भवतां स्पष्टता अस्ति खलु मान्यः? कश्चन प्रश्नः? नास्ति, प्रश्नः नास्ति महोदय। अस्तु सम्यक् मान्यः। तर्हि सम्यक्। वयम् इदानीम् अग्रिमं सिद्धान्तविचारं तत्र चर्चयेम। एकक्षणं रेकार्ड् आन् अस्ति। सम्यक्। तत्र अधुना अग्रे किं कथयति? क्विप्चा इत्येव सिद्धे। एतत् पश्यन्तु, क्विप्चा इति सूत्रमस्ति खलु कौमुदीक्रमेण 83तमं सूत्रं पूर्वं पठितमस्ति अस्माभिः। नाम ब्रह्मः, भ्रूणः, वृत्रः इत्येतेषु क्विप्च इत्यनेन क्विप् भवितुमर्हति। क्विप् तत्र पूर्वं पठितं क्विप्च इति सूत्रं भूते एव भवति अथवा भविष्यति एव भवति, वर्तमाने एव प्रत्ययः भवति इति तु न कथयति खलु। कस्मिन्नपि वा कालस्य, कस्यचिद् वा कालस्य विवक्षायाम् अथवा कस्मिन्नपि उपपदे कस्माच्चिदपि धातोः तत्र क्विप् इति प्रत्ययः भवितुमर्हति खलु। अतः तेनैव क्विप् सिद्धः अत्र। तर्हि तेनैव सिद्धः यदि पुनः तर्हि क्विप् किमर्थम् अत्र वक्तव्यः इति प्रश्नः जायते। पूर्वपक्षः उत्तिष्ठति। तर्हि तत्र न्यायः अस्ति। सिद्धे सति आरभ्यमाणो विधिः नियमाय भवति। न क्विप् च इत्यनेन एव क्विपि सिद्धे आरभ्यमाणः अथवा आरब्धः एषः ब्रह्मभ्रूणवृत्रेषु क्विप् इति विधिः नियमाय भवति इत्युक्तं। नियमार्थमिदं नियमाय भवति। तर्हि सः कः नियमः यत् एतेन क्विबारम्भेन ज्ञाप्यते? क्विबारम्भेण ज्ञाप्यते सः नियमः कः? तं नियममपि कथयति। ब्रह्मादिष्वेव नाम क्विप् भवतु। नाम ब्रह्मादीनि यानि उपपदानि अत्र परिगणितानि, ब्रह्मन् भ्रूण वृत्र इति त्रीणि उपपदानि परिगणितानि खलु। एतेषु उपपदेषु सत्स्वेव तत्र अ, हन धातोः क्विप् भवतु। हन धातोः क्विप् चेत् तर्हि ब्रह्मादिषु एतेषु त्रिषु उपपदेषु सत्सु एव भवतु, अन्यत् उपपदं न। एतदर्थम् एतस्य क्विपः प्रयोजनम् अस्ति। एकः नियमः एषः क्रियते। द्वितीयः नियमः हन्तेरेव। नाम ब्रह्मादीनि एतानि त्रीणि उपपदानि सन्ति चेत् तर्हि केवलं हन् धातोः एव क्विप् भवति। अन्यं धातुं तत्र क्विपं कर्तुं वयं स्वीकर्तुं न शक्नुमः इति द्वितीयः नियमः। पुनः तृतीयः नियमः भूते एव। नाम ब्रह्मादिषु उपपदेषु सत्सु हन् धातोः यदि क्विप् करणीयः तर्हि भूतकालार्थे एव सः भवति, अन्यकालार्थे न भवति इति तृतीयः नियमः। पुनः क्विप् एव चतुर्थः नियमः। नाम ब्रह्मादिषु उपपदेषु सत्सु तत्र हन् धातोः यदि क्विप् प्रत्ययः वक्तव्यः भूतकाल ब्रह्मादिषु सत्सु उपपदेषु हन् धातोः तत्र भूतकालार्थे क्विप् एव भवति। अन्यः कोऽपि प्रत्ययः केनापि सूत्रेण तत्र यदि प्राप्तः भवति सः न भवति इति भावः। भवितुं तु अच् प्रत्ययः अपि भवितुमर्हति नन्दिग्रहिपचादिभ्यो लुणिन्यचः इत्यनेन। यतः तत्रापि विशेषणकालनिर्बन्धः नास्ति, आकृतिगणः सः। परन्तु तथा न भवति। अतः
एवं चतुर्विधः अत्र नियमः अस्ति। नाम सिद्धे सति आरभ्यमाणः एषः ब्रह्मभ्रूणवृत्तेषु गुपिति नियमः भ्रूणवृत्तेषु गुपिति सूत्रं चतुर्विधं नियमं ज्ञापयति इत्यस्ति। इति काशिका इति काशिकायाम् उक्तं वर्तते तत्र। चतु काशिका। हा महोदय, चतुर्विधः तत्र नियमार्थमस्ति एतत् सूत्रं प्रथमं। द्वितीयमस्ति ब्रह्मादिषु एव भवति इति द्वितीयमस्ति। आ, परन्तु तत्र हन्तेर्धातोः एव परे भूतार्थे इति अस्ति इति तृतीयः नियमः। चतुर्थः किम् अस्ति? कुबे इति वा किमस्ति चतुर्थः? क्विप् एव, नाम क्विप् प्रत्ययः एव भवति, अन्यः प्रत्ययः न भवति न भवति चतुर्थः। अस्तु अस्तु। इति चतुर्थः नियमः। एवं चत्वारः नियमाः अत्र भवन्ति एतस्य विधेः आरम्भेण इति काशिकाकारः कथयति इति भावः। अस्तु महोदय। स्पष्टं खलु? आम्, तर्हि पश्यन्तु। इति काशिकाकारस्य मतम् उपस्थाप्य अग्रे कथयति। ब्रह्मादिष्वेव अपि च ब्रह्मादिष्वेव अग्रे पश्यन्तु। क्विप् एव इति, ब्रह्मादिष्वेव क्विप् एव इति द्विविधः नियमः इति भाष्यम्। भाष्ये तु चतुर्विधः नियमः न उक्तः वर्तते इति कथयति भट्टोजिदीक्षितमहोदयः। भाष्ये तु द्विविधः एव नियमः उक्तः वर्तते। काशिकाकारः किञ्चित् इतोपि अतिरिक्तम् उक्तवान् इति दीक्षितः अत्र नाम तत्र समालोचनं कुर्वन्नस्ति इत्यस्ति विषयः। तर्हि एवम् अस्य सूत्रस्य आरम्भस्य प्रयोजनं सिद्धे सति आरभ्यमाणः विधिर्नियमाय भवति इति नियमस्य उपस्थापनेन तस्य औचित्यं च अस्माभिः अत्र दृष्टं मान्यः। स्पष्टं खलु मान्यः? आम् आम् महोदय। तर्हि अग्रिमं सूत्रमधुना पठामः। सुकर्म पाप मंत्र पुण्येषु कृञः इत्यस्ति अग्रिमं सूत्रम्। सुकर्म पाप मंत्र पुण्येषु क्रियः। तर्हि सूत्रे द्वे पदे स्तः। सुकर्म पाप मंत्र पुण्येषु सप्तमी विभक्तेः एकवचनं, क्रियः इति पंचमी विभक्तेः पंचमी विभक्तेः एकवचनं। सुश्च कर्म च पापञ्च मन्त्रश्च पुण्यञ्च सुकर्म पाप मंत्र पुण्यानि तेषु सुकर्म पाप मंत्र पुण्य सुकर्म पाप मंत्र पुण्येषु इति त्रयतरयोगद्वन्द्वसमासः अत्र भवति। किञ्च उपपदसप्तमी एषा अस्ति शास्त्रीया, नाम उपपदस्य व्यवस्थापिका सप्तमी एषा अस्ति। कर्मणि इति अनुवर्तते, तत्र उक्तं खलु सहे च इति यावत् कर्मणि इति अनुवर्तते तस्य अनुवृत्तिः भवति, क्विपः अनुवृत्तिः भवति। किञ्च धातोः प्रत्ययः परश्च भूते, एते चत्वारः अधिकाराः अत्र सम्बद्धाः भवन्ति। तर्हि सूत्रार्थं पश्येम। सौ कर्मादिषु च, नाम सूत्रे सु इति परिगणितः खलु। पश्यन्तु, सु इति उपपदे, न सु इति उपपदे इति वक्तुं शक्यते। सु इति उपपदे अथवा सु इति यदा पूर्वं भवति धातोः। कर्मादीनि च उपपदानि सन्ति। कर्मन् पाप मंत्र पुण्य एतेषु च उपपदेषु कर्मादिषु च क्रियः क्विप् स्यात्। नाम अत्र स्वादिषु इति वक्तव्ये सौ कर्मादिषु इति उक्तवान्। नाम स्वादिषु इत्यनेन कदाचित् सुऔजस् इत्येतेषां भ्रान्तिः यथा न स्यात् तदर्थं सूत्रार्थे विभज्य उक्तवान्। सौ कर्मादिषु च क्रियः क्विप् स्यात् इत्युक्तम्।
एते उपपदाः सन्ति वा महोदय? उपपदानि सन्ति एतानि। उपपदानि सन्ति। चत्वारि उपपदानि सन्ति, सु कर्मन् पाप मन्त्र पुण्य एतानि। सम्यक् क्रियः क्विप् स्यात्। तर्हि अत्रापि सः एव प्रश्नः उत्तिष्ठति। कः? भोः, क्विप् च इत्यनेन एव क्विप् सिद्ध्यति खलु, किमर्थमिदमपि सूत्रम्? तर्हि तत्र तदेव अत्रापि सः एव विषयः। कः? सिद्धे सति आरभ्यमाणः विधिनियमाय भवति। तर्हि कः कः नियमः अत्र प्रवर्तते? त्रिविधोऽत्र नियमः इति काशिका। नाम त्रिप्रकारकः नियमः अत्र अस्ति इति काशिकादिषु उच्यते। काशिकायाम् अस्ति। अत्र पश्यन्तु ते सः ते त्रयः नियमः के इति पश्यन्तु, व्याख्याता स्पष्टयति। सुकर्मादिषु भूते क्रियः क्विब् एव। नाम सुकर्मादिषु उपपदेषु भूतकालार्थे कृ धातोः क्विप् एव भवति। यदि सुकर्मादीनि उपपदानि सन्ति भूतकालः च विवक्षितः तर्हि क्रियधातोः क्विब् एव भवति, अन्यः प्रत्ययः न भवति इति एकः नियमः। द्वितीयः नियमः, सुकर्मादिषु उपपदेषु भूते क्रियधातोः एव क्विप् भवति। अत्र यः कोऽपि अन्यः धातुः न स्वीकर्तुं शक्यते। प्रथमे नियमे च अन्यः कोऽपि प्रत्ययः स्वीकर्तुं न शक्यते इति द्वितीयः नियमः। पुनः सुकर्मादिषु भूते एव, भूते एव सुकर्मादीनि उपपदानि यदि सन्ति, क्रियधातोः च क्विब् यदि वक्तव्यः तर्हि भूतकालार्थे एव भवति इति तृतीयः च नियमः अत्र क्रियते इति भावः इत्यस्ति विषयः। तत्र त्रि त्रिविधः एव अस्ति किल महोदय? तत्र त्रिविधः कुत्र? सकर्मादिषु भूते क्रुय् क्विबेति इति किं उक्तम्। शक्यते? श्रूयते वा? आं श्रूयते? श्रूयते, किं शक्यते इति? नियमद्वयमेव अस्ति किल? नियमत्रयं कुत्र अस्ति? अ, तदेव अत्र पश्यन्तु एकक्षणम्। हा, वदामि। सुकर्मादिषु उपपदेषु भूते क्रियः क्विप् एव भवतु, अन्यः प्रत्ययः न हा, भवतु इति एकः अस्तु, क्विप् नियमः स्पष्टः। प्रत्ययस्य विषयः तत्तु स्पष्टम्। अस्तु। हम्म। ओ, तस्मात् धातोः विवरणं पुनः च कुर्मः। एषः क्विप् क्रियधातोः एव भवतु इति द्वितीयः नियमः। हा, कृ धातोः विषय। अस्तु। ओ, तृतीयः नियमः भूते एव भवतु इति। सकर्म सुकर्मादिषु भूते। ओके, अस्तु। प्रथमं तु प्रत्ययः स्वीकृतः, तस्मात् धातु स्वीकृतः, तस्मात् उपपदं स्वीकृत्य तत्र नियमं हा, वदति हा। किल? अस्तु। अपि च चतुर्थापि भवितुमर्हति, किमर्थं न परिगणितम् इति अग्रे स्पष्टं स्यात्। चतुर्थः नियमः कः? सुकर्मादिषु उपपदेषु एव भवतु। पूर्वमपि अस्ति न पूर्वं गतसूत्रे अपि अस्ति खलु हा, चतुर्थः। अस्तु सः अस्तु। अत्र किमर्थं त्यक्तः इति तु द्रष्टव्यम्, अग्रे पश्यामः। एवं वा? अस्तु अस्तु। तर्हि उदाहरणानि: सुकृत्, कर्मकृत्, पापकृत्, मन्त्रकृत्, पुण्यकृत्। एकम् उदाहरणं निर्मितं चेत् अन्यत् सर्वमपि सिद्धं भवति, क्लेशः नास्ति। तर्हि सुकृत् नाम शोभनं कृतवान्, उत्तमं कृतवान्। सु इति उत्तमार्थे शोभनार्थे भवति। शोभनशब्दस्य संस्कृते अर्थः उत्तमम् इति। भाषान्तरेषु कदाचित् कर्णाटके आन्ध्रे च तस्य भिन्नः अर्थः भवति, तथा अत्र अर्थः नास्ति। तर्हि उत्तमं कृतवान्, शोभनं कृतवान्, तर्हि सु इति तत्र उपपदे कृ धातोः क्विप् भवति, क्विपः सर्वलोपः भवति। ततश्च अत्र ह्रस्वस्य पितिकृतितुक इत्यनेन तुगागमः भवति। सुकृत् पुनः सुबुत्पत्तिः भवति, तस्य हल्ङ्यायना इत्यनेन सुप्रत्ययस्य लोपः भवति। सुकृत्, सुकृतौ, सुकृतः, एवं रूपाणि भवन्ति। एवमेव कर्मण्युपपदे कर्मकृत्, कर्मकृतौ, कर्मकृतः, न लोपः प्रातिपदान्तस्य इत्यनेन नकारस्य लोपः तु भवति। एवमेव पाप इति उपपदे पापं कृतवान् इति पापकृत, पापकृतौ, पापकृतः, मन्त्रं कृतवान् इति मन्त्रकृत, मन्त्रकृतौ, मन्त्रकृतः, पुण्यं कृतवान् इति पुण्यकृत, पुण्यकृतौ, पुण्यकृतः इत्येवं रूपाणि तत्र ज्ञातव्यानि मान्याः।
स्त्रीलिङ्गे अपि एवमेव भवति। स्त्रीलिङ्गे सरिच्छब्दवत् रूपाणि भविष्यन्ति। एषा कर्मकृत् नाम कर्म कृतवती, पापं कृतवती, मन्त्रं कृतवती, किमपि एवं। स्पष्टं, स्पष्टानि उदाहरणानि मन्यः। आं महोदय, स्पष्टमस्ति। हम्म। अग्रे पश्यन्तु, क्विब् एव इति नियमात् कर्म कृतवान् इत्यत्र आणना, तानि त्रीणि नियमानि अत्र परिगणयति अधुना, नाम त्रिविधः अत्र नियमः भवति इति काशिकायां यदुक्तं खलु। अत्र क्विप् एव भवति इति नियमात् कर्म कृतवान् इत्यत्र आणन, केन आणन? कर्मण्यण् इति सूत्रमस्ति खलु, तेन अणन भवति। अ? अन्यथा कर्म कृतवान् इति अर्थे तर्हि कर्मकारः इति अनिष्टं रूपं स्यात्, परन्तु कर्मकृत् इत्येव अपेक्षितम्। अत्र क्विप् एव अपेक्षितः इति भावः। पुनः वदतु महोदय, तत् न अवगतम्। क्विप् एव नाम स्वादिषु उपपदेषु स्वादिषु कर्मादिषु च येषु उपपदेषु क्रियधातोः क्विप् एव भवतु इति एकः नियमः पठितः खलु, अत्र पश्यतु प्रथमः नियमः। सत्यम्। तथा नियमः यदा कृतः तदा कर्म कृतवान् इति विवक्षायां, नाम कर्मनिति उपपदमपि अस्ति, कृधातुः अपि अस्ति, अतः कर्म कृतवान् इत्यर्थे अण् न भवति, केन? कर्मण्यण्। यतः कर्म कृतवान् इत्यत्र कर्मन् इति कर्मपदम् अस्ति, कर्तुरीप्सिततमं अस्तु कर्म इति अस्तु। कर्मपदम् अस्ति, अतः अत्र अण् न भवति, अन्यथा कर्मकारः यदि अनिष्टं रूपं स्यात् इति भावः। कर्म उपपदं भवति, कृ धातु भवति इति कारणात् तत्र कर्मणि अण् इति सूत्रात् तत्र अण् न भवति इत्येव। आम् अस्तु। इति। परन्तु कर्म कृतवान् इति, कर्म इति द्वितीया विभक्ति न, सप्तम्यन्तं तत्र उपपदं सप्तम्यन्त। अस्तु। हा। न न सप्तम्यन्तमो भवति। कुम्भं, न कुम्भं करोति इति कर्मण कर्म न कर्म करोति इति कर्म अस्ति किल तत्र, अतः आम् तत्र अस्तु अस्तु, कुम्भं करोति इति अर्थे अस्तु। इति वत्। इतिवत् अस्तु। तदर्थे स्पष्टम्। आचार्य, आं मन्यः। अन्विहिते कर्मकारः इति रूपमपि सिद्ध्यति खलु, परन्तु भूते नास्ति। न न, तत्रापि अन्या काचित् व्यवस्था अस्ति प्रायः। कर्मण् किमपि पठितं पूर्वं, कर्मकरः इति उदाहरणम् आगतं कुत्रचित्, तत्र अण् न भवति इति किमपि अपवादः कश्चन आसीत्, अच् प्रत्ययः वा कश्चन आसीत्, अपवादः वा इति एकक्षणं पश्यतु। कर्मकारः इति अशुद्धः प्रयोगः। एकक्षणं पश्यतु, अहं स्मरामि। प्रियः शच, हा, एतत् पश्यतु, एतत् पठितम् अस्माभिः। करोतिर्धातुः स्त्रियं शप् प्रत्ययो भवति, चकारक्यप् न न न, एतत्तु भिन्नम् आगतम्, एतत् नास्ति। कुत्रचित् आगतः एकः विचारः। अस्ति महोदय, कस्मिन् सूत्रे कर्मणि भृत्यौ इति अस्ति सूत्रे। कर्मणि भृत्ये, वृत्तौ 3 टु कर्मणि भृतौ। 22 तत् पठितं किल अत्र अस्माभिः। आगच्छतु। कर्मशब्दे उपपदे करोतिष्ठः टप् प्रत्ययः भवति। कर्मकरः भृतकः, तत्र टप् प्रत्ययः अणः अपवादः अस्ति इति पूर्वं पठितमासीत् अस्माकं लक्ष्मणञ्जी। लक्ष्मणमहोदय, आम् आचार्य, आम् आम्। स्पष्टं खलु? अतः कर्मकारः न भवति, न च कर्मकारी। कर्मकरः कर्मकरी एवमेव भवति, यदि भूतार्थः न विवक्षितः। भूतार्थः यदि तर्हि तु कर्मकृत् तावत्। सम्यक्। क्रियः एव इति नियमात् द्वितीयः नियमः कृतः खलु, क्रियः एव भवति। अत्र पश्यन्तु, मन्त्रम् अधीतवान् इति मन्त्राध्यायः। हम्म? तत्र मन्त्रम् अधीतवान् इति मन्त्राध्यायः
मंत्र उपपदे अधि उपसर्गपूर्वक इङ् धातु इङ् अध्ययने तस्मात् अण् भवति। अधि मंत्र अधि इ आ अचण्यणिति इत्यनेन ई स्थाने वृद्धि ऐ अधि ऐ अ आयादेशः अधि आय यण् अध्याय मन्त्राध्यायः। तर्हि क्रियः एव भवति एषः क्विप्। क्रिय भिन्नः धातुः यः कोऽपि स्यात् यः यथा अत्र इङ् धातुः अध्ययनार्थकः स्वीकृतः तस्मात् क्विप् न भवतु एतदर्थं क्रियः एव इत्युक्तम्। अन्यथा अत्रापि यदि क्विप् जायेत तर्हि कथं रूपं स्यात् मन्त्रा मंत्र अधि इ क्विप् क्विपः सर्वलोपः मंत्र अधि सवर्णदीर्घः भविष्यति अधि इ न न अधि इ हा सवर्णदीर्घः भविष्यति मंत्र अधी पुनः सुबुधपुत्तौ सस्य रुत्व विसर्गे सति मन्त्राधीः इति अनिष्टं रूपं स्यात् यदि क्वित् प्रत्ययः स्यात् तद् न भवेत्। एतदर्थं तत्र किमुक्तम् एतदर्थं तत्र उक्तं यत् प्रकृते अ, तत्र क्रियः एव एषः प्रत्ययः क्विप् भवति भिन्नात् धातोः न भवति इति भावः। स्पष्टं खलु वान्यः? आमाचार्य। सम्यक्। तदेव अत्र न क्विप् इत्युक्तम्। अग्रे पश्यन्तु भूते एव इति नियमः तृतीयः नियमः कृतः। भूते एव इति नियमात् मन्त्रं करोति वर्तमानकालः करिष्यति भविष्यत्कालः वा नाम करोति अथवा करिष्यति इति विवक्षायां न क्विप् अत्र क्विप् न भवति इति नियमः अस्ति इति। सम्यक्। इदानीं पश्यन्तु चतुर्थः नियमः अत्र यः काशिकाकारेण न परिगणितः सः नियमः अत्र उच्यते यद्विषये अस्माभिः पूर्वं चर्चा आरब्धा आसीत्। किं स्वादिषु एव इति नियमाभाव अथ न न न सः नियमः नास्ति। ओहो तथा सः नियमः नास्ति त्रिविधः एव नियमः अस्ति। स्वादिषु एव इति नियमाभावात् नाम स्वादिषु सत्सु एव एषः क्रियः क्विप् भवतु इति नियमः नास्ति। यः त्रिविधः नियमः अस्ति सः नियमः एव अत्र अस्ति। ते त्रयः नियमाः एव अत्र सन्ति चतुर्थः नियमः नास्ति। किमर्थं नास्ति? लक्ष्यानुरोधेन नास्ति। लक्ष्याणि कानि लक्ष्याणि सन्ति शास्त्रकृत् भाष्यकृत् इति वदन्ति। नियमाभावात् अन्यस्मिन् उपपदे क्विप् नाम सुकर्मा सुकर्म पाप मंत्र इत्यादयः ये इत्यादीनि यानि उपपदानि सन्ति तस्मात् भिन्ने उपपदे सत्यपि कृ धातोः क्विप् भूतार्थे भवितुम् अर्हति इति अस्ति। तेन किं? तेन शास्त्रं कृतवान् इति शास्त्रकृत् एवं खलु। अपि च भाष्यं कृतवान् इति भाष्यकृत् सूत्रं कृतवान् इति सूत्रकृत् पाकं कृतवान् इति पाककृत् बहूनि उदाहरणानि अत्र भवितुम् अर्हन्ति इति अस्ति अत्रत्यः विशेषः मान्यः। तर्हि एतदर्थमेव एषः नियमः अत्र न कृतः। किं भाष्य व्याख्याता किं कथयति पश्यामः। अत्र वक्तुं किमपि नास्ति यदा किमपि नोक्तवान् स्वादिष्वेव इति स्वकर्मादिषु पञ्च सौम्यः स्मयः किमपि नोक्तवान् नाम मूलेव स्पष्टम् अस्ति। तदेव यदि प्रश्नः स्यात् यत् चतुर्थः नियमः अत्र किमर्थं न लक्ष्यानुरोधेन एव अपि च बहुलमपि अस्ति। हम्म। कृतो बहुलमिति तु सिद्धान्तितमेव अस्ति अतः लक्ष्यानुरोधेन चतुर्थः नियमः अत्र न भवति। त्रिविधः एव नियमः अत्र भवति इति भावः। एवमस्ति विषयः।
आचार्य, आं मान्य। क्षम्यताम् आचार्य, एकवारम् एतत् पङ्क्ति पठतु आचार्य। स्वादिषु एव इति नियम अभावात् अन्य अन्य अन्यस्मिन्नपि उपपदे क्विप्। अत्र नकारद्वयमस्ति खलु? हा, तदस्ति खलु। नमो ह्रस्वादजिगमो नित्यं सन् अच्युतः सन्नच्युतः। अन्यस्मिन् प्लस् अपि, अन्यस्मिन्नपि। तस्मिन् इति, तस्मिन् इति निर्दिष्टे ङमुडागमः अस्ति, नुडागमः अस्ति मान्य। नमो ह्रस्वादजिगमो नित्यम् इत्यनेन अस्तु अस्तु आचार्य। स्पष्टं खलु मान्य? अहं निषेधं कृतवान् इति चिन्तितवान्। ह ह न इति हा उक्त्वा निषेधं कृतवान् इति चिन्तितवान्। हा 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 हा। न अस्तु इति अस्तु। तथा तथा अन्यस्मिन् अपि उपपदे कुप्। अस्तु, तर्हि अहं चिन्तयामि एतावता पर्याप्तम्। इतः अग्रे अग्रिमकक्षायां पठामः महोदय। महोदय शृणोमि, आम् अन्ते आचार्य, आम्। अन्ते ईषद् भाग न श्रुतवती, शृणोमि महोदय। आम्, अन्ते अत्यन्तमुख्यः विचारः प्रवृत्तः अस्ति। एवं वा? अस्तु महोदय, यतः शृणोमि। एतादृशः प्रयोगाः प्रसिद्धाः सन्ति आम् शास्त्रकृतभाष्ये। आम्, एतदेकवारं श्रूयते। दूरवाणी आगतं अस्तु ततः अस्तु, तत्र क्षम्यताम्। भवतु मङ्गलाचरणं तर्हि कुर्मः। ॐ विश्वानि देवसवितर्गृतानि परासु वा यद्भद्रं तन्न आसु वा वाक्यकारं वरदचिं वरदं भाष्यकारं भाष्यकारं पतञ्जलिं पतञ्जलिं पाणिनिं पाणिनिं सूत्रकारं सूत्रकारं च च प्रणतोऽस्मि प्रणतोऽस्मि मुनित्रयम्। मुनित्रयम्। श्रौत्रार्हन्ति च श्रोत्राः नैर्गुण्यैर्महर्षिभिरहरदिवन्तोऽष्टुयमानोऽप्यमणो विभुरविजयते पूर्वार्धे कथिता सूर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणस्यास्य एकसप्ततितमः पाठः अस्माकं क्रमसम्पन्नतां गतः। अग्रिमे पाठे अग्रिमविषयमादाय पुनः उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः, भवद्भ्यः श्रोतृभ्यः मान्यः नमो नमः। शुभदिनम्।